राहुस्तोत्रम् अथ राहुस्तोत्रप्रारम्भः। ओमस्य श्रीराहुस्तोत्रमहामन्त्रस्य वामदेव ऋषिः अनुष्टुप् छन्दः राहुर्देवता। राहुप्रसाद सिद्ध्यर्थे जपे विनियोगः। काश्यप उवाच शृण्वन्तु मुनयः सर्वे राहुप्रीतिकरं स्तवम्। सर्वरोगप्रशमनं विषभीतिहरं परम्। सर्वसम्पत्करं चैव गुह्यमेतदनुत्तमम्। आदरेण प्रवक्ष्यामि श्रूयतामवधानतः। राहुः सूर्यरिपुश्चैव विषज्वालिभयाननः। सुधांशु वैरिशमात्मा विष्णु चक्रहितो बली। भुजगेशस्तीक्ष्णदंष्ट्रक्रूरकर्माग्रहाधिपः। द्वादशैतानि नामानि नित्यं यो नियतः पठेत्। जप्त्वा तु प्रतिमानं यांसि सजामाशसु स्थितां। नीलैर्गन्धाक्षतैः पुष्पैः भक्त्या सम्पूजयत्नतः। विधिना वह्निमादाय दूर्वान्नाजाहुतिक्रमात्। तन्मन्त्रेणैव जुहुयाद्यवदष्टोत्तरं शतम्। हुत्वैवं भक्तिमान् राहुं प्रार्थयेत् ग्रहनायकम्। सर्वापद्विनिवृत्त्यर्थं प्राञ्जलिः प्रणतो नरः। राहुकराळवदन रविचन्द्रभयङ्कर। तमोरूप नमस्तुभ्यं प्रसादं कुरु सर्वदा। सिंहिकासुत सूर्यारे सिद्धगन्धर्वपूजित। सिंहवाहनमस्तुभ्यं सर्वान् रोगान् निवारय। कृपाणफलकाहस्तत्रिशूलिन्वरदायक। गरळातिगराळास्य गदान् मे नाशयाखिलम्। स्वरभानो सर्पवदन सुधाकर विमर्दन। सुरासुरवरस्तुत्य सर्वदा त्वं प्रसीद मे। इति सम्प्रार्थितो राहुः दुष्टस्थानगतोऽपि वा। सुप्रीतो जायते तस्य सर्वान् रोगान् विनाशयत्। विषान् जायते भीति महारोगस्य का कथा। सर्वान् कामान् वाप्नोति नष्टं राज्यमवाप्नुयात्। एवं पठेदनुदिनं स्तवराजमेतं मर्त्यः। प्रसन्नहृदयो विजितेन्द्रियो यः आरोग्यमायुरतुलं लभते। सुपुत्रान् सर्वे ग्रहा विषमगाः सुरति प्रसन्नाः। इति राहुस्तोत्रम् सम्पूर्णम्। राहुस्तोत्रम् अथ राहुः
स्तोत्रप्रारम्भः। ॐ श्रीराहुस्तोत्रमहामन्त्रस्य वामदेव ऋषिः अनुष्टुप् छन्दः राहुर्देवता। राहुप्रसादसिद्ध्यर्थे जपे विनियोगः काश्यप उवाच। शृण्वन्तु मुनयः सर्वे राहुप्रीतिकरं स्तवम् सर्वरोगप्रशमनं विषभीतिहरं परम्। सर्वसम्पत्करं चैव गुह्यमेतदनुत्तमम् आदरेण प्रवक्ष्यामि श्रूयतामवधानतः। राहुः सूर्यरिपुश्चैव विषज्वालिभयाननः सुधांशुवैरिष्यमात्मा विष्णु चक्रहितो बली। भुजगेशस्तीक्ष्णदंष्ट्रक्रूरकर्माग्रहाधिपः द्वादशैतानि नामानि नित्यं यो नियत पठे। जप्त्वा तु प्रतिमानं यांसि सजामाश सुस्थिताम् नीलैर्गन्धाक्षतैः पुष्पैः भक्त्या सम्पूजयत्नतः। विधिना वह्निमादाय दूर्वान्नाजाहुतिक्रमात् तन्मन्त्रेणैव जुहुयाद्यवदष्टोत्तरं शतम्। हुत्वैवं भक्तिमान् राहुं प्रार्थयेत् ग्रहनायकम् सर्वापद्विनिवृत्त्यर्थं प्राञ्जलिः प्रणतो नरः। राहुकराळवदन रविचन्द्रभयङ्कर तमोरूप नमस्तुभ्यं प्रसादं कुरु सर्वदा। सिंहिकासुत सूर्यारे सिद्धगन्धर्वपूजित सिंहवाहनमस्तुभ्यं सर्वान् रोगान् निवारय। कृपाणफलकाहस्तत्रिशूलिन्वरदायक गरडातिगराळास्य गदान् मे नाशयाखिलम्। स्वरभानो सर्पवदन सुधाकर विमर्दन सुरासुरवरस्तुत्य सर्वदा त्वं प्रसीद मे। इति सम्प्रार्थितो राहुः दुष्टस्थानगतोऽपि वा सुप्रीतो जायते तस्य सर्वान् रोगान् विनाशयत्। विषान् जायते भीति महारोगस्य का कथा सर्वान् कामान् वाप्नोति नष्टं राज्यमवाप्नुयात्। एवं पठेदनुदिनं स्तवराजमेतं मर्त्यः प्रसन्नहृदयो विजितेन्द्रियो यः आरोग्यमायुरतुल लभते सुपुत्रान् सर्वे ग्रहा विषमगाः सुरति प्रसन्नाः। इति राहुस्तोत्रम् सम्पूर्णम्। राहुस्तोत्रम् अथ राहुस्तोत्रप्रारम्भः। ॐ श्री
राहुप्रसादसिद्ध्यर्थे जपे विनियोगः काश्यप उवाच शृण्वन्तु मुनयः सर्वे राहुप्रीतिकरं स्तवम् सर्वरोगप्रशमनं विषभीतिहरं परम् सर्वसम्पत्करं चैव गुह्यमेतदनुत्तमम् आदरेण प्रवक्ष्यामि श्रूयतामवधानतः राहुः सूर्यरिपुश्चैव विषज्वालिभयाननः सुधांशुवैरिष्यमात्मा विष्णुचक्रहितो बली भुजगेशस्तीक्ष्णदंष्ट्रक्रूरकर्माग्रहाधिपः द्वादशैतानि नामानि नित्यं यो नियत पठे जप्त्वा तु प्रतिमारम्यांसि सजामाशसुस्थिताम् नीलैर्गन्धाक्षतैः पुष्पैः भक्त्या सम्पूजयत्नतः विधिना वह्निमादाय दूर्वान्नाजाहुतिक्रमात् तन्मन्त्रेणैव जुहुयाद्यवदष्टोत्तरं शतम् हुत्वैवं भक्तिमान् राहुं प्रार्थयेत् ग्रहनायकम् सर्वापद्विनिवृत्त्यर्थं प्राञ्जलिः प्रणतो नरः राहुकराळवदन रविचन्द्रभयङ्कर तमोरूप नमस्तुभ्यं प्रसादं कुरु सर्वदा सिंहिकासुत सूर्यारे सिद्धगन्धर्वपूजित सिंहवाहनमस्तुभ्यं सर्वान् रोगान् निवारय कृपाणफलकाहस्तत्रिशूलिन्वरदायक गरळातिगराळास्य गदान् मे नाशयाखिलम् स्वरभानो सर्पवदन सुधाकर विमर्दन सुरासुरवरस्तुत्य सर्वदा त्वं प्रसीद मे इति सम्प्रार्थितो राहुः दुष्टस्थानगतोऽपि वा सुप्रीतो जायते तस्य सर्वान् रोगान् विनाशयत् विषान् जायते भीति महारोगस्य का कथा सर्वान् कामान् वाप्नोति नष्टं राज्यमवाप्नुयात् एवं पठेदनुदिनं स्तवराजमेतं मर्त्यर् प्रसन्नहृदयो विजितेन्द्रियो यः आरोग्यमायुरतुल लभते सुपुत्रान् सर्वे ग्रहा विषमगाः सुरति प्रसन्नाः इति राहुस्तोत्रम् सम्पूर्णम् राहुस्तोत्रम् अथ राहुस्तोत्रप्रारम्भः ओमस्य श्रीराहुस्तोत्रमहामन्त्रस्य वामदेव ऋषिः अनुष्टुप् राहुर्देवता राहुप्रसादसिद्ध्यर्थे जपे विनियोगः काश्यप उवाच
शृण्वन्तु मुनय सर्वे राहुः प्रीतिकरं स्तवम् सर्वरोगप्रशमनं विषभीतिहरं परम् सर्वसम्पत्करं चैव गुह्यमेतदनुत्तमम् आदरेण प्रवक्ष्यामि श्रूयतामवधानतः राहुः सूर्यरिपुश्चैव विषज्वालिभयानन्ः सुधांशु वैरिष्यमात्मा विष्णु चक्रहितो बली भुजगेशस्तीक्ष्णदंष्ट्रक्रूरकर्माग्रहाधिपः द्वादशैतानि नामानि नित्यं यो नियत पठे जप्त्वा तु प्रतिमारम्यांसि सजामाशसुस्थितां नीलैर्गन्धाक्षतैः पुष्पैः भक्त्या सम्पूजयत्नतः विधिना वह्निमादाय दूर्वान्नाजाहुतिक्रमात् तन्मन्त्रेणैव जुहुयाद्यवदष्टोत्तरं शतम् हुत्वैवं भक्तिमान् राहुं प्रार्थयेत् ग्रहनायकम् सर्वापद्विनिवृत्त्यर्थं प्राञ्जलिः प्रणतो नरः राहुकराळवदन रविचन्द्रभयङ्कर तमोरूप नमस्तुभ्यं प्रसादं कुरु सर्वदा सिंहिकासुत सूर्यारे सिद्धगन्धर्वपूजित सिंहवाहनमस्तुभ्यं सर्वान् रोगान् निवारय कृपाणफलकाहस्तत्रिशूलिन्वरदायक गरळातिगराळास्य गदां मे नाशयाखिलम् स्वरभानो सर्पवदन सुधाकर विमर्दन सुरासुरवरस्तुत्य सर्वदा त्वं प्रसीद मे इति सम्प्रार्थितो राहुः दुष्टस्थानगतोऽपि वा सुप्रीतो जायते तस्य सर्वान् रोगान् विनाशयत् विषान जायते भीति महारोगस्य का कथा सर्वान् कामान् वाप्नोति नष्टं राज्यमवाप्नुयात् एवं पठेदनुदिनं स्तवराजमेतं मर्त्यर् प्रसन्नहृदयो विजितेन्द्रियो यः आरोग्यमायुरतुल लभते सुपुत्रान् सर्वे ग्रहा विषमगाः सुरति प्रसन्नाः इति राहुस्तोत्रम् सम्पूर्णम् राहुस्तोत्रम् अथ राहुस्तोत्रप्रारम्भः ॐ श्रीराहुस्तोत्रमहामन्त्रस्य वामदेव ऋषिः अनुष्टुप् छन्दः राहुर्देवता राहुप्रसादसिद्ध्यर्थे जपे विनियोगः काश्यप उवाच शृण्वन्तु मुनय सर्वे राहुः प्रीतिकरं स्तवम् सर्वरो
प्रशमनं विषभीतिहरं परम् सर्वसम्पत्करं चैव गुह्यमेतदनुत्तमम् आदरेण प्रवक्ष्यामि श्रूयतामवधानतः राहुः सूर्यरिपुश्चैव विषज्वालिभयानन्ः सुधांशुवैरिष्यमात्मा विष्णु चक्रहितो बली भुजगेशस्तीक्ष्णदंष्ट्रक्रूरकर्माग्रहाधिपः द्वादशैतानि नामानि नित्यं यो नियत पठे जप्त्वा तु प्रतिमानं यांसि सजामाश सुस्थिताम् नीलैर्गन्धाक्षतैः पुष्पैः भक्त्या सम्पूजयत्नतः विधिना वह्निमादाय दूर्वान्नाजाहुतिक्रमात् तन्मन्त्रेणैव जुहुयाद्यवदष्टोत्तरं शतम् हुत्वैवं भक्तिमान् राहुं प्रार्थयेत् ग्रहनायकम् सर्वापद्विनिवृत्त्यर्थं प्राञ्जलिः प्रणतो नरः राहुकराळवदन रविचन्द्रभयङ्कर तमोरूप नमस्तुभ्यं प्रसादं कुरु सर्वदा सिंहिकासुत सूर्यारे सिद्धगन्धर्वपूजित सिंहवाहनमस्तुभ्यं सर्वान् रोगान् निवारय कृपाणफलकाहस्तत्रिशूलिन्वरदायक गरळातिगराळास्य गदान् मे नाशयाखिलम् स्वरभानो सर्पवदन सुधाकर विमर्दन सुरासुरवरस्तुत्य सर्वदा त्वं प्रसीद मे इति सम्प्रार्थितो राहुः दुष्टस्थानगतोऽपि वा सुप्रीतो जायते तस्य सर्वान् रोगान् विनाशयत् विषान् जायते भीति महारोगस्य का कथा सर्वान् कामान् वाप्नोति नष्टं राज्यमवाप्नुयात् एवं पठेदनुदिनं स्तवराजमेतं मर्त्यर् प्रसन्नहृदयो विजितेन्द्रियो यः आरोग्यमायुरतुल लभते सुपुत्रान् सर्वे ग्रहा विषमगाः सुरति प्रसन्नाः इति राहुस्तोत्रं सम्पूर्णम् राहुस्तोत्रम् अथ राहुस्तोत्रप्रारम्भः ॐ श्रीराहुस्तोत्रमहामन्त्रस्य वामदेव ऋषिः अनुष्टुप् छन्दः राहुर्देवता राहुप्रसादसिद्ध्यर्थे जपे विनियोगः काश्यप उवाच शृण्वन्तु मुनयः सर्वे राहुप्रीतिकरं स्तवम् सर्वरोगप्रशमनं विषभीतिहरं परम्
सर्वसम्पत्करं चैव गुह्यमेतदनुत्तमम् आदरेण प्रवक्ष्यामि श्रूयतामवधानतः। राहुः सूर्यरिपुश्चैव विषज्वालिभयाननः सुधांशुवैरिष्यमात्मा विष्णुचक्रहितो बली। भुजगेशस्तीक्ष्णदंष्ट्रक्रूरकर्माग्रहाधिपः द्वादशैतानि नामानि नित्यं यो नियत पठे। जप्त्वा तु प्रतिमारम्यांसि सजामाशसुस्थिताम् नीलैर्गन्धाक्षतैः पुष्पैः भक्त्या सम्पूजयत्नतः। विधिना वह्निमादाय दूर्वान्नाजाहुतिक्रमात् तन्मन्त्रेणैव जुहुयाद्यवदष्टोत्तरं शतम्। हुत्वैवं भक्तिमान् राहुं प्रार्थयेत् ग्रहनायकम् सर्वापद्विनिवृत्त्यर्थं प्राञ्जलिः प्रणतो नरः। राहुकराळवदन रविचन्द्रभयङ्कर तमोरूप नमस्तुभ्यं प्रसादं कुरु सर्वदा। सिंहिकासुत सूर्यारे सिद्धगन्धर्वपूजित सिंहवाहनमस्तुभ्यं सर्वान् रोगान् निवारय। कृपाणफलकाहस्तत्रिशूलिन्वरदायक गरडातिगराळास्य गदान् मे नाशयाखिलम्। स्वरभानो सर्पवदन सुधाकर विमर्दन सुरासुरवरस्तुत्य सर्वदा त्वं प्रसीद मे। इति सम्प्रार्थितो राहुः दुष्टस्थानगतोऽपि वा सुप्रीतो जायते तस्य सर्वान् रोगान् विनाशयत्। विषान् जायते भीति महारोगस्य का कथा सर्वान् कामान् वाप्नोति नष्टं राज्यमवाप्नुयात्। एवं पठेदनुदिनं स्तवराजमेतं मर्त्यर् प्रसन्नहृदयो विजितेन्द्रियो यः आरोग्यमायुरतुलं लभते सुपुत्रान् सर्वे ग्रहा विषमगाः सुरति प्रसन्नाः। इति राहुस्तोत्रम् सम्पूर्णम्। राहुस्तोत्रम्। अथ राहुस्तोत्रप्रारम्भः। ॐ श्रीराहुस्तोत्रमहामन्त्रस्य वामदेव ऋषिः अनुष्टुप् छन्दः राहुर्देवता। राहुप्रसादसिद्ध्यर्थे जपे विनियोगः काश्यप उवाच। शृण्वन्तु मुनयः सर्वे राहुप्रीतिकरं स्तवम्। सर्वरोगप्रशमनं विषभीतिहरं परम्। सर्वसम्पत्करं चैव गुह्यमेतदनुत्तमम् आदरेण
श्रूयतामवधानतः राहुः सूर्यरिपुश्चैव विषज्वालिभयानन्ः सुधांशु वैरिष्यमात्मा विष्णु चक्रहितो बली भुजगेशस्तीक्ष्णदंष्ट्रक्रूरकर्माग्रहाधिपः द्वादशैतानि नामानि नित्यं यो नियत पठे जप्त्वा तु प्रतिमारम्यां सजामाशसुस्थितां नीलैर्गन्धाक्षतैः पुष्पैः भक्त्या सम्पूजयत्नतः विधिना वह्निमादाय दूर्वान्नाजाहुतिक्रमात् तन्मन्त्रेणैव जुहुयाद्यवदष्टोत्तरं शतम् हुत्वैवं भक्तिमान् राहुं प्रार्थयेत् ग्रहनायकम् सर्वापद्विनिवृत्त्यर्थं प्राञ्जलिः प्रणतो नरः राहुकराळवदन रविचन्द्रभयङ्कर तमोरूप नमस्तुभ्यं प्रसादं कुरु सर्वदा सिंहिकासुत सूर्यारे सिद्धगन्धर्वपूजित सिंहवाहनमस्तुभ्यं सर्वान् रोगान् निवारय कृपाणफलकाहस्तत्रिशूलिन्वरदायक गरळातिगराळास्य गदान् मे नाशयाखिलम् स्वरभानो सर्पवदन सुधाकर विमर्दन सुरासुरवरस्तुत्य सर्वदा त्वं प्रसीद मे इति सम्प्रार्थितो राहुः दुष्टस्थानगतोऽपि वा सुप्रीतो जायते तस्य सर्वान् रोगान् विनाशयत् विषान् जायते भीति महारोगस्य का कथा सर्वान् कामान् वाप्नोति नष्टं राज्यमवाप्नुयात् एवं पठेदनुदिनं स्तवराजमेतं मर्त्यर् प्रसन्नहृदयो विजितेन्द्रियो यः आरोग्यमायुरतुल लभते सुपुत्रान् सर्वे ग्रहा विषमगाः सुरति प्रसन्नाः इति राहुस्तोत्रम् सम्पूर्णम् राहुस्तोत्रम् अथ राहुस्तोत्रप्रारम्भः ॐ श्रीराहुस्तोत्रमहामन्त्रस्य वामदेव ऋषिः अनुष्टुप् छन्दः राहुर्देवता राहुप्रसादसिद्ध्यर्थे जपे विनियोगः काश्यप उवाच शृण्वन्तु मुनयः सर्वे राहुप्रीतिकरं स्तवम् सर्वरोगप्रशमनं विषभीतिहरं परम् सर्वसम्पत्करं चैव गुह्यमेतदनुत्तमम् आदरेण प्रवक्ष्यामि श्रूयतामवधानतः राहुः सूर्यरिपुश्चैव विषज्वालिभयानन्ः
बली भुजगेशस्तीक्ष्णदंष्ट्रक्रूरकर्माग्रहाधिपः द्वादशैतानि नामानि नित्यं यो नियत पठे जप्त्वा तु प्रतिमानं यांसि सजामाश सुस्थितां नीलैर्गन्धाक्षतैः पुष्पैः भक्त्या सम्पूजयत्नतः विधिना वह्निमादाय दूर्वान्नाजाहुतिक्रमात् तन्मन्त्रेणैव जुहुयाद्यवदष्टोत्तरं शतम् हुत्वैवं भक्तिमान् राहुं प्रार्थयेत् ग्रहनायकम् सर्वापद्विनिवृत्त्यर्थं प्राञ्जलिः प्रणतो नरः राहुकराळवदन रविचन्द्रभयङ्कर तमोरूप नमस्तुभ्यं प्रसादं कुरु सर्वदा सिंहिकासुत सूर्यारे सिद्धगन्धर्वपूजित सिंहवाहनमस्तुभ्यं सर्वान् रोगान् निवारय कृपाणफलकाहस्तत्रिशूलिन्वरदायक गरळातिगराळास्य गदान् मे नाशयाखिलम् स्वरभानो सर्पवदन सुधाकर विमर्दन सुरासुरवरस्तुत्य सर्वदा त्वं प्रसीद मे इति सम्प्रार्थितो राहुः दुष्टस्थानगतोऽपि वा सुप्रीतो जायते तस्य सर्वान् रोगान् विनाशयत् विषान जायते भीति महारोगस्य का कथा सर्वान् कामान् वाप्नोति नष्टं राज्यमवाप्नुयात् एवं पठेदनुदिनं स्तवराजमेतं मर्त्यर् प्रसन्नहृदयो विजितेन्द्रियो यः आरोग्यमायुरतुल लभते सुपुत्रान् सर्वे ग्रहा विषमगाः सुरति प्रसन्नाः इति राहुस्तोत्रम् सम्पूर्णम् राहुस्तोत्रम् अथ राहुस्तोत्रप्रारम्भः ॐ श्रीराहुस्तोत्रमहामन्त्रस्य वामदेव ऋषिः अनुष्टु छन्दः राहुर्देवता राहुप्रसादसिद्ध्यर्थे जपे विनियोगः काश्यप उवाच शृण्वन्तु मुनयः सर्वे राहुप्रीतिकरं स्तवम् सर्वरोगप्रशमनं विषभीतिहरं परम् सर्वसम्पत्करं चैव गुह्यमेतदनुत्तमम् आदरेण प्रवक्ष्यामि श्रूयतामवधानतः राहुः सूर्यरिपुश्चैव विषज्वालिभयानन्ः सुधांशुवैरिष्यमात्मा विष्णु चक्राहितो बली भुजगेशस्तीक्ष्णदंष्ट्रक्रूरकर्माग्रहाधिपः
द्वादशैतानि नामानि नित्यं यो नियत पठे जप्त्वा तु प्रतिमानं यांसि सजामाश सुस्थिताम् नीलैर्गन्धाक्षतैः पुष्पैः भक्त्या सम्पूजयत्नतः विधिना वह्निमादाय दूर्वान्नाजाहुतिक्रमात् तन्मन्त्रेणैव जुहुयाद्यवदष्टोत्तरं शतम् हुत्वैवं भक्तिमान् राहुं प्रार्थयेत् ग्रहनायकम् सर्वापद्विनिवृत्त्यर्थं प्राञ्जलिः प्रणतो नरः राहो कराळवदन रविचन्द्र भयङ्कर तमोरूप नमस्तुभ्यं प्रसादं कुरु सर्वदा सिंहिकासुत सूर्यारे सिद्धगन्धर्वपूजित सिंहवाहनमस्तुभ्यं सर्वान् रोगान् निवारय कृपाणफलकाहस्तत्रिशूलिन्वरदायक गरळातिगराळास्य गदान् मे नाशयाखिलम् स्वरभानो सर्पवदन सुधाकर विमर्दन सुरासुरवरस्तुत्य सर्वदा त्वं प्रसीद मे इति सम्प्रार्थितो राहुः दुष्टस्थानगतोऽपि वा सुप्रीतो जायते तस्य सर्वान् रोगान् विनाशयत् विषान् जायते भीति महारोगस्य का कथा सर्वान् कामान् वाप्नोति नष्टं राज्यमवाप्नुयात् एवं पठेदनुदिनं स्तवराजमेतं मर्त्यर् प्रसन्नहृदयो विजितेन्द्रियो यः आरोग्यमायुरतुल लभते सुपुत्रान् सर्वे ग्रहा विषमगाः सुरति प्रसन्नाः इति राहुस्तोत्रम् सम्पूर्णम् राहुस्तोत्रम् अथ राहुस्तोत्रप्रारम्भः ॐ श्रीराहुस्तोत्रमहामन्त्रस्य वामदेव ऋषिः अनुष्टुप् छन्दः राहुर्देवता राहुप्रसादसिद्ध्यर्थे जपे विनियोगः काश्यप उवाच शृण्वन्तु मुनयः सर्वे राहुप्रीतिकरं स्तवम् सर्वरोगप्रशमनं विषभीतिहरं परम् सर्वसम्पत्करं चैव गुह्यमेतदनुत्तमम् आदरेण प्रवक्ष्यामि श्रूयतामवधानतः राहुः सूर्यरिपुश्चैव विषज्वालिभयानन्ः सुधांशु वैरिष्यमात्मा विष्णु चक्रहितो बली भुजगेशस्तीक्ष्णदंष्ट्रक्रूरकर्माग्रहाधिपः द्वादशैतानि नामानि नित्यं यो नियत पठे जप्त्वा तु प्रतिमा
विधिना वह्निमादाय दूर्वान्नाजाहुतिक्रमात् तन्मन्त्रेणैव जुहुयाद्यवदष्टोत्तरं शतम् हुत्वैवं भक्तिमान् राहुं प्रार्थयेत् ग्रहनायकम् सर्वापद्विनिवृत्त्यर्थं प्राञ्जलि प्रणतो नरः राहुकराळवदन रविचन्द्रभयङ्कर तमोरूप नमस्तुभ्यं प्रसादं कुरु सर्वदा सिंहिकासुत सूर्यारे सिद्धगन्धर्वपूजित सिंहवाहनमस्तुभ्यं सर्वान् रोगान् निवारय कृपाणफलकाहस्तत्रिशूलिन् वरदायक गरळातिगराळास्य गदान् मे नाशयाखिलम् स्वरभानो सर्पवदन सुधाकर विमर्दन सुरासुरवरस्तुत्य सर्वदा त्वं प्रसीद मे इति सम्प्रार्थितो राहुः दुष्टस्थानगतोऽपि वा सुप्रीतो जायते तस्य सर्वान् रोगान् विनाशयत् विषान् जायते भीति महारोगस्य का कथा सर्वान् कामान् वाप्नोति नष्टं राज्यमवाप्नुयात् एवं पठेदनुदिनं स्तवराजमेतं मर्त्यर् प्रसन्नहृदयो विजितेन्द्रियो यः आरोग्यमायुरतुलं लभते सुपुत्रान् सर्वे ग्रहा विषमगाः सुरति प्रसन्नाः इति राहुस्तोत्रम् सम्पूर्णम् राहुस्तोत्रम् अथ राहुस्तोत्रप्रारम्भः ॐ श्रीराहुस्तोत्रमहामन्त्रस्य वामदेव ऋषिः अनुष्टुप् छन्दः राहुर्देवता राहुप्रसादसिद्ध्यर्थे जपे विनियोगः काश्यप उवाच शृण्वन्तु मुनयः सर्वे राहुप्रीतिकरं स्तवम् सर्वरोगप्रशमनं विषभीतिहरं परम् सर्वसम्पत्करं चैव गुह्यमेतदनुत्तमम् आदरेण प्रवक्ष्यामि श्रूयतामवधानतः राहुः सूर्यरिपुश्चैव विषज्वालिभयानन्ः सुधांशुवैरिष्यमात्मा विष्णुचक्रहितो बली भुजगेशस्तीक्ष्णदंष्ट्रक्रूरकर्माग्रहाधिपः द्वादशैतानि नामानि नित्यं यो नियत पठे जप्त्वा तु प्रतिमानं यांसि सजामाश सुस्थितां नीलैर्गन्धाक्षतैः पुष्पैः भक्त्या सम्पूजयत्नतः विधिना वह्निमादाय दूर्वान्नाजाहुतिक्रमात् तन्मन्त्रेणैव
तन्मन्त्रेणैव जुहुयाद्यवदष्टोत्तरं शतम् हुत्वैवं भक्तिमान् राहुं प्रार्थयेत् ग्रहनायकम् सर्वापद्विनिवृत्त्यर्थं प्राञ्जलिः प्रणतो नरः राहुकराळवदन रविचन्द्र भयङ्कर तमोरूप नमस्तुभ्यं प्रसादं कुरु सर्वदा सिंहिकासुत सूर्यारे सिद्धगन्धर्वपूजित सिंहवाहनमस्तुभ्यं सर्वान् रोगान् निवारय कृपाणफलकाहस्तत्रिशूलिन्वरदायक गरळातिगराळास्य गदान् मे नाशयाखिलम् स्वरभानो सर्पवदन सुधाकर विमर्दन सुरासुरवरस्तुत्य सर्वदा त्वं प्रसीद मे इति सम्प्रार्थितो राहुः दुष्टस्थानगतोऽपि वा सुप्रीतो जायते तस्य सर्वान् रोगान् विनाशयत् विषान् जायते भीति महारोगस्य का कथा सर्वान् कामान् वाप्नोति नष्टं राज्यमवाप्नुयात् एवं पठेदनुदिनं स्तवराजमेतं मर्त्यर् प्रसन्नहृदयो विजितेन्द्रियो यः आरोग्यमायुरतुलं लभते सुपुत्रान् सर्वे ग्रहाः विषमगाः सुरति प्रसन्नाः इति राहुस्तोत्रम् सम्पूर्णम् राहुस्तोत्रम् अथ राहुस्तोत्रप्रारम्भः ॐ श्रीराहुस्तोत्रमहामन्त्रस्य वामदेव ऋषिः अनुष्टुप् छन्दः राहुर्देवता राहुप्रसादसिद्ध्यर्थे जपे विनियोगः काश्यप उवाच शृण्वन्तु मुनयः सर्वे राहुप्रीतिकरं स्तवम् सर्वरोगप्रशमनं विषभीतिहरं परम् सर्वसम्पत्करं चैव गुह्यमेतदनुत्तमम् आदरेण प्रवक्ष्यामि श्रूयतामवधानतः राहुः सूर्यरिपुश्चैव विषज्वालिभयानन्ः सुधांशुवैरिशमात्मा विष्णुचक्राहितो बली भुजगेशस्तीक्ष्णदंष्ट्रक्रूरकर्माग्रहाधिपः द्वादशैतानि नामानि नित्यं यो नियत पठे जप्त्वा तु प्रतिमारम्यांसि सजामाश सुस्थिताम् नीलैर्गन्धाक्षतैः पुष्पैः भक्त्या सम्पूजयत्नतः विधिना वह्निमादाय दूर्वान्नाजाहुतिक्रमात् तन्मन्त्रेणैव जुहुयाद्यवदष्टोत्तरं शतम् हुत्वैवं भक्तिमान्
रविचन्द्रभयङ्कर तमोरूप नमस्तुभ्यं प्रसादं कुरु सर्वदा सिंहिकासुत सूर्यारे सिद्धगन्धर्वपूजित सिंहवाहनमस्तुभ्यं सर्वान् रोगान् निवारय कृपाणफलकाहस्तत्रिशूलिन्वरदायक गरडातिगराळास्य गदान् मे नाशयाखिलम् स्वरभानो सर्पवदन सुधाकर विमर्दन सुरासुरवरस्तुत्य सर्वदा त्वं प्रसीद मे इति सम्प्रार्थितो राहुः दुष्टस्थानगतोऽपि वा सुप्रीतो जायते तस्य सर्वान् रोगान् विनाशयत् विषान् जायते भीति महारोगस्य का कथा सर्वान् कामान् वाप्नोति नष्टं राज्यमवाप्नुयात् एवं पठेदनुदिनं स्तवराजमेतं मर्त्यर् प्रसन्नहृदयो विजितेन्द्रियो यः आरोग्यमायुरतुल लभते सुपुत्रान् सर्वे ग्रहा विषमगाः सुरति प्रसन्नाः इति राहुस्तोत्रम् सम्पूर्णम् राहुस्तोत्रम् अथ राहुस्तोत्रप्रारम्भः ॐ श्रीराहुस्तोत्रमहामन्त्रस्य वामदेव ऋषिः अनुष्टुप् छन्दः राहुर्देवता राहुप्रसादसिद्ध्यर्थे जपे विनियोगः काश्यप उवाच शृण्वन्तु मुनयः सर्वे राहुप्रीतिकरं स्तवम् सर्वरोगप्रशमनं विषभीतिहरं परम् सर्वसम्पत्करं चैव गुह्यमेतदनुत्तमम् आदरेण प्रवक्ष्यामि श्रूयतामवधानतः राहुः सूर्यरिपुश्चैव विषज्वालिभयानन्ः सुधांशु वैरिष्यमात्मा विष्णु चक्राहितो बली भुजगेशस्तीक्ष्णदंष्ट्रक्रूरकर्माग्रहाधिपः द्वादशैतानि नामानि नित्यं यो नियत पठे जप्त्वा तु प्रतिमारम्यां सजामाश सुस्थितां नीलैर्गन्धाक्षतैः पुष्पैः भक्त्या सम्पूजयत्नतः विधिना वह्निमादाय दूर्वान्नाजाहुतिक्रमात् तन्मन्त्रेणैव जुहुयाद्यवदष्टोत्तरं शतम् हुत्वैवं भक्तिमान् राहुं प्रार्थयेत् ग्रहनायकम् सर्वापद्विनिवृत्त्यर्थं प्राञ्जलि प्रणतो नरः राहुकराळवदन रविचन्द्रभयङ्कर तमोरूप नमस्तुभ्यं
प्रसादं कुरु सर्वदा सिंहिकासुत सूर्यारे सिद्धगन्धर्वपूजित सिंहवाहनमस्तुभ्यं सर्वान् रोगान् निवारय कृपाणफलकाहस्तत्रिशूलिन्वरदायक गरडातिगराळास्य गदान् मे नाशयाखिलम् स्वरभानो सर्पवदन सुधाकर विमर्दन सुरासुरवरस्तुत्य सर्वदा त्वं प्रसीद मे इति सम्प्रार्थितो राहुः दुष्टस्थानगतोऽपि वा सुप्रीतो जायते तस्य सर्वान् रोगान् विनाशयत् विषान जायते भीति महारोगस्य का कथा सर्वान् कामान् वाप्नोति नष्टं राज्यमवाप्नुयात् एवं पठेदनुदिनं स्तवराजमेतं मर्त्यः प्रसन्नहृदयो विजितेन्द्रियो यः आरोग्यमायुरतुलं लभते सुपुत्रान् सर्वे ग्रहा विषमगाः सुरति प्रसन्नाः इति राहुस्तोत्रम् सम्पूर्णम् राहुस्तोत्रम् अथ राहुस्तोत्रप्रारम्भः ॐ श्रीराहुस्तोत्रमहामन्त्रस्य वामदेव ऋषिः अनुष्टुप् छन्दः राहुर्देवता राहुप्रसादसिद्ध्यर्थे जपे विनियोगः काश्यप उवाच शृण्वन्तु मुनयः सर्वे राहुप्रीतिकरं स्तवम् सर्वरोगप्रशमनं विषभीतिहरं परम् सर्वसम्पत्करं चैव गुह्यमेतदनुत्तमम् आदरेण प्रवक्ष्यामि श्रूयतामवधानतः राहुः सूर्यरिपुश्चैव विषज्वालिभयानन्ः सुधांशुवैरिष्यमात्मा विष्णुचक्रहितो बली भुजगेशस्तीक्ष्णदंष्ट्रक्रूरकर्माग्रहाधिपः द्वादशैतानि नामानि नित्यं यो नियतं पठे जप्त्वा तु प्रतिमारं यांसि सजामाश सुस्थिताम् नीलैर्गन्धाक्षतैः पुष्पैः भक्त्या सम्पूजयत्नतः विधिना वह्निमादाय दूर्वान्नाजाहुतिक्रमात् तन्मन्त्रेणैव जुहुयाद्यवदष्टोत्तरं शतम् हुत्वैवं भक्तिमान् राहुं प्रार्थयेत् ग्रहनायकम् सर्वापद्विनिवृत्त्यर्थं प्राञ्जलिः प्रणतो नरः राहुकराळवदन रविचन्द्रभयङ्कर तमोरूप नमस्तुभ्यं प्रसादं कुरु सर्वदा सिंहिकासुत सूर्यारे सिद्धगन्धर्व
कृपाणफलकाहस्तत्रिशूलिन्वरदायक गरडातिगराळास्य गदान्मे नाशयाखिलम् स्वरभानो सर्पवदन सुधाकर विमर्दन सुरासुरवरस्तुत्य सर्वदा त्वं प्रसीद मे इति सम्प्रार्थितो राहुः दुष्टस्थानगतोऽपि वा सुप्रीतो जायते तस्य सर्वान् रोगान् विनाशयत् विषान जायते भीति महारोगस्य का कथा सर्वान् कामान् वाप्नोति नष्टं राज्यमवाप्नुयात् एवं पठेदनुदिनं स्तवराजमेतं मर्त्यः प्रसन्नहृदयो विजितेन्द्रियो यः आरोग्यमायुरतुलं लभते सुपुत्रान् सर्वे ग्रहाः विषमगाः सुरति प्रसन्नाः इति राहुस्तोत्रम् सम्पूर्णम् राहुस्तोत्रम् अथ राहुस्तोत्रप्रारम्भः ॐ श्रीराहुस्तोत्रमहामन्त्रस्य वामदेव ऋषिः अनुष्टुप् छन्दः राहुर्देवता राहुप्रसादसिद्ध्यर्थे जपे विनियोगः काश्यप उवाच शृण्वन्तु मुनयः सर्वे राहुप्रीतिकरं स्तवम् सर्वरोगप्रशमनं विषभीतिहरं परम् सर्वसम्पत्करं चैव गुह्यमेतदनुत्तमम् आदरेण प्रवक्ष्यामि श्रूयतामवधानतः राहुः सूर्यरिपुश्चैव विषज्वालिभयानन्ः सुधांशुवैरिष्यमात्मा विष्णु चक्रहितो बली भुजगेशस्तीक्ष्णदंष्ट्रक्रूरकर्माग्रहाधिपः द्वादशैतानि नामानि नित्यं यो नियत पठे जप्त्वा तु प्रतिमारम्यां सजामाश सुस्थितां नीलैर्गन्धाक्षतैः पुष्पैः भक्त्या सम्पूजयत्नतः विधिना वह्निमादाय दूर्वान्नाजाहुतिक्रमात् तन्मन्त्रेणैव जुहुयाद्यवदष्टोत्तरं शतम् हुत्वैवं भक्तिमान् राहुं प्रार्थयेत् ग्रहनायकम् सर्वापद्विनिवृत्त्यर्थं प्राञ्जलि प्रणतो नरः राहुकराळवदन रविचन्द्रभयङ्कर तमोरूप नमस्तुभ्यं प्रसादं कुरु सर्वदा सिंहिकासुत सूर्यारे सिद्धगन्धर्वपूजित सिंहवाहनमस्तुभ्यं सर्वान् रोगान् निवारय कृपाणफलकाहस्तत्रिशूलिन्वरदायक
गरळातिगराळास्य गदान् मे नाशयाखिलम् स्वरभानो सर्पवदन सुधाकर विमर्दन सुरासुरवरस्तुत्य सर्वदा त्वं प्रसीद मे इति सम्प्रार्थितो राहुः दुष्टस्थानगतोऽपि वा सुप्रीतो जायते तस्य सर्वान् रोगान् विनाशयत् विषान् जायते भीति महारोगस्य का कथा सर्वान् कामान् वाप्नोति नष्टं राज्यमवाप्नुयात् एवं पठेदनुदिनं स्तवराजमेतं मर्त्यः प्रसन्नहृदयो विजितेन्द्रियो यः आरोग्यमायुरतुलं लभते सुपुत्रान् सर्वे ग्रहा विषमगाः सुरति प्रसन्नाः इति राहुस्तोत्रम् सम्पूर्णम् राहुस्तोत्रम् अथ राहुस्तोत्रप्रारम्भः ॐ श्रीराहुस्तोत्रमहामन्त्रस्य वामदेव ऋषिः अनुष्टुप् छन्दः राहुर्देवता राहुप्रसादसिद्ध्यर्थे जपे विनियोगः काश्यप उवाच शृण्वन्तु मुनयः सर्वे राहुप्रीतिकरं स्तवम् सर्वरोगप्रशमनं विषभीतिहरं परम् सर्वसम्पत्करं चैव गुह्यमेतदनुत्तमम् आदरेण प्रवक्ष्यामि श्रूयतामवधानतः राहुः सूर्यरिपुश्चैव विषज्वालिभयानन्ः सुधांशु वैरिशमात्मा विष्णु चक्रहितो बली भुजगेशस्तीक्ष्णदंष्ट्रक्रूरकर्माग्रहाधिपः द्वादशैतानि नामानि नित्यं यो नियत पठे जप्त्वा तु प्रतिमारम्यां सजामाशसु स्थितां नीलैर्गन्धाक्षतैः पुष्पैः भक्त्या सम्पूजयत्नतः विधिना वह्निमादाय दूर्वान्नाजाहुतिक्रमात् तन्मन्त्रेणैव जुहुयाद्यवदष्टोत्तरं शतम् हुत्वैवं भक्तिमान् राहुं प्रार्थयेत् ग्रहनायकम् सर्वापद्विनिवृत्त्यर्थं प्राञ्जलि प्रणतो नरः राहुकराळवदन रविचन्द्रभयङ्कर तमोरूप नमस्तुभ्यं प्रसादं कुरु सर्वदा सिंहिकासुत सूर्यारे सिद्धगन्धर्वपूजित सिंहवाहनमस्तुभ्यं सर्वान् रोगान् निवारय कृपाणफलकाहस्तत्रिशूलिन् वरदायक गरळातिगराळास्य गदान् मे नाशयाखिलम् स्वरभान
जायते तस्य सर्वान् रोगान् विनाशयत् विषान जायते भीति महारोगस्य का कथा सर्वान् कामान् वाप्नोति नष्टं राज्यमवाप्नुयात् एवं पठेदनुदिनं स्तवराजमेतं मर्त्यः प्रसन्नहृदयो विजितेन्द्रियो यः आरोग्यमायुरतुलं लभते सुपुत्रान् सर्वे ग्रहा विषमगाः सुरति प्रसन्नाः इति राहुस्तोत्रम् सम्पूर्णम्। राहुस्तोत्रम् अथ राहुस्तोत्रप्रारम्भः। ओमस्य श्रीराहुस्तोत्रमहामन्त्रस्य वामदेव ऋषिः अनुष्टुप् छन्दः राहुर्देवता राहुप्रसादसिद्ध्यर्थे जपे विनियोगः काश्यप उवाच शृण्वन्तु मुनयः सर्वे राहुप्रीतिकरं स्तवम् सर्वरोगप्रशमनं विषभीतिहरं परम् सर्वसम्पत्करं चैव गुह्यमेतदनुत्तमम् आदरेण प्रवक्ष्यामि श्रूयतामवधानतः राहुः सूर्यरिपुश्चैव विषज्वालिभयानन्ः सुधांशुवैरिष्यमात्मा विष्णु चक्रहितो बली भुजगेशस्तीक्ष्णदंष्ट्रक्रूरकर्माग्रहाधिपः द्वादशैतानि नामानि नित्यं यो नियत पठे जप्त्वा तु प्रतिमारं यांसि सजामाश सुस्थिताम् नीलैर्गन्धाक्षतैः पुष्पैः भक्त्या सम्पूजयत्नतः विधिना वह्निमादाय दूर्वान्नाजाहुतिक्रमात् तन्मन्त्रेणैव जुहुयाद्यवदष्टोत्तरं शतम् हुत्वैवं भक्तिमान् राहुं प्रार्थयेत् ग्रहनायकम् सर्वापद्विनिवृत्त्यर्थं प्राञ्जलिः प्रणतो नरः राहुकराळवदन रविचन्द्रभयङ्कर तमोरूप नमस्तुभ्यं प्रसादं कुरु सर्वदा सिंहिकासुत सूर्यारे सिद्धगन्धर्वपूजित सिंहवाहनमस्तुभ्यं सर्वान् रोगान् निवारय कृपाणफलकाहस्तत्रिशूलिन्वरदायक गरडातिगराळास्य गदान् मे नाशयाखिलम् स्वरभानो सर्पवदन सुधाकर विमर्दन सुरासुरवरस्तुत्य सर्वदा त्वं प्रसीद मे इति सम्प्रार्थितो राहुः दुष्टस्थानगतोऽपि वा सुप्रीतो जायते तस्य सर्वान् रोगान् विनाशयत् विषान जायते भीति
प्रसन्नहृदयो विजितेन्द्रियो यः आरोग्यमायुरतुल लभते सुपुत्रान् सर्वे ग्रहा विषमगाः सुरति प्रसन्नाः इति राहुस्तोत्रम् सम्पूर्णम्। राहुस्तोत्रम् अथ राहुस्तोत्रप्रारम्भः। ओमस्य श्रीराहुस्तोत्रमहामन्त्रस्य वामदेव ऋषिः अनुष्टुप् छन्दः राहुर्देवता। राहुप्रसादसिद्ध्यर्थे जपे विनियोगः काश्यप उवाच। शृण्वन्तु मुनयः सर्वे राहुप्रीतिकरं स्तवम् सर्वरोगप्रशमनं विषभीतिहरं परम्। सर्वसम्पत्करं चैव गुह्यमेतदनुत्तमम् आदरेण प्रवक्ष्यामि श्रूयतामवधानतः। राहुः सूर्यरिपुश्चैव विषज्वालिभयाननः सुधांशु वैरिष्यमात्मा विष्णु चक्रहितो बली। भुजगेशस्तीक्ष्णदंष्ट्रक्रूरकर्माग्रहाधिपः द्वादशैतानि नामानि नित्यं यो नियत पठे। जप्त्वा तु प्रतिमारम्यां सजामाशसु स्थिताम् नीलैर्गन्धाक्षतैः पुष्पैः भक्त्या सम्पूजयत्नतः। विधिना वह्निमादाय दूर्वान्नाजाहुतिक्रमात् तन्मन्त्रेणैव जुहुयाद्यवदष्टोत्तरं शतम्। हुत्वैवं भक्तिमान् राहुं प्रार्थयेत् ग्रहनायकम् सर्वापद्विनिवृत्त्यर्थं प्राञ्जलिः प्रणतो नरः। राहुकराळवदन रविचन्द्रभयङ्कर तमोरूप नमस्तुभ्यं प्रसादं कुरु सर्वदा। सिंहिकासुत सूर्यारे सिद्धगन्धर्वपूजित सिंहवाहनमस्तुभ्यं सर्वान् रोगान् निवारय। कृपाणफलकाहस्तत्रिशूलिन्वरदायक गरळातिगराळास्य गदान् मे नाशयाखिलम्। स्वरभानो सर्पवदन सुधाकर विमर्दन सुरासुरवरस्तुत्य सर्वदा त्वं प्रसीद मे। इति सम्प्रार्थितो राहुः दुष्टस्थानगतोऽपि वा सुप्रीतो जायते तस्य सर्वान् रोगान् विनाशयत्। विषान् जायते भीति महारोगस्य का कथा सर्वान् कामान् वाप्नोति नष्टं राज्यमवाप्नुयात्। एवं पठेदनुदिनं स्तवराजमेतं मर्त्यर् प्रसन्नहृदयो विजितेन्द्रियो यः आरोग्यमायुरतुल लभते
सुपुत्रान् सर्वे ग्रहा विषमगाः सुरति प्रसन्नाः इति राहुस्तोत्रम् सम्पूर्णम्। राहुस्तोत्रम्। अथ राहुस्तोत्रप्रारम्भः। ओमस्य श्रीराहुस्तोत्रमहामन्त्रस्य वामदेव ऋषिः अनुष्टुप् छन्दः राहुर्देवता। राहुप्रसादसिद्ध्यर्थे जपे विनियोगः काश्यप उवाच। शृण्वन्तु मुनयः सर्वे राहुप्रीतिकरं स्तवम् सर्वरोगप्रशमनं विषभीतिहरं परम्। सर्वसम्पत्करं चैव गुह्यमेतदनुत्तमम् आदरेण प्रवक्ष्यामि श्रूयतामवधानतः। राहुः सूर्यरिपुश्चैव विषज्वालिभयानन्ः सुधांशु वैरिशमात्मा विष्णु चक्रहितो बली। भुजगेशस्तीक्ष्णदंष्ट्रक्रूरकर्माग्रहाधिपः द्वादशैतानि नामानि नित्यं यो नियत पठे। जप्त्वा तु प्रतिमारम्यां सजामाशसु स्थितां नीलैर्गन्धाक्षतैः पुष्पैः भक्त्या सम्पूजयत्नतः। विधिना वह्निमादाय दूर्वान्नाजाहुतिक्रमात् तन्मन्त्रेणैव जुहुयाद्यवदष्टोत्तरं शतम्। हुत्वैवं भक्तिमान् राहुं प्रार्थयेत् ग्रहनायकम् सर्वापद्विनिवृत्त्यर्थं प्राञ्जलिः प्रणतो नरः। राहुकराळवदन रविचन्द्रभयङ्कर तमोरूप नमस्तुभ्यं प्रसादं कुरु सर्वदा। सिंहिकासुत सूर्यारे सिद्धगन्धर्वपूजित सिंहवाहनमस्तुभ्यं सर्वान् रोगान् निवारय। कृपाणफलकाहस्तत्रिशूलिन्वरदायक गरडातिगराळास्य गदान् मे नाशयाखिलम्। स्वरभानो सर्पवदन सुधाकर विमर्दन सुरासुरवरस्तुत्य सर्वदा त्वं प्रसीद मे। इति सम्प्रार्थितो राहुः दुष्टस्थानगतोऽपि वा सुप्रीतो जायते तस्य सर्वान् रोगान् विनाशयत्। विषान जायते भीति महारोगस्य का कथा सर्वान् कामान् वाप्नोति नष्टं राज्यमवाप्नुयात्। एवं पठेदनुदिनं स्तवराजमेतं मर्त्यः प्रसन्नहृदयो विजितेन्द्रियो यः आरोग्यमायुरतुल लभते सुपुत्रान् सर्वे ग्रहा विषमगाः सुरति प्रसन्नाः इति राहुस्तोत्रम्।
राहुस्तोत्रम् अथ राहुस्तोत्रप्रारम्भः। ओमस्य श्रीराहुस्तोत्रमहामन्त्रस्य वामदेव ऋषिः अनुष्टुप् छन्दः राहुर्देवता। राहुप्रसादसिद्ध्यर्थे जपे विनियोगः काश्यप उवाच। शृण्वन्तु मुनयः सर्वे राहुप्रीतिकरं स्तवम् सर्वरोगप्रशमनं विषभीतिहरं परम्। सर्वसम्पत्करं चैव गुह्यमेतदनुत्तमम् आदरेण प्रवक्ष्यामि श्रूयतामवधानतः। राहुः सूर्यरिपुश्चैव विषज्वालिभयानन्ः सुधांशु वैरिष्यमात्मा विष्णु चक्रहितो बली। भुजगेशस्तीक्ष्णदंष्ट्रक्रूरकर्माग्रहाधिपः द्वादशैतानि नामानि नित्यं यो नियत पठे। जप्त्वा तु प्रतिमारम्यांसि सजामाशसु स्थिताम् नीलैर्गन्धाक्षतैः पुष्पैः भक्त्या सम्पूजयत्नतः। विधिना वह्निमादाय दूर्वान्नाजाहुतिक्रमात् तन्मन्त्रेणैव जुहुयाद्यवदष्टोत्तरं शतम्। हुत्वैवं भक्तिमान् राहुं प्रार्थयेत् ग्रहनायकम् सर्वापद्विनिवृत्त्यर्थं प्राञ्जलिः प्रणतो नरः। राहुकराळवदन रविचन्द्र भयङ्कर तमोरूप नमस्तुभ्यं प्रसादं कुरु सर्वदा। सिंहिकासुत सूर्यारे सिद्धगन्धर्वपूजित सिंहवाहनमस्तुभ्यं सर्वान् रोगान् निवारय। कृपाणफलकाहस्तत्रिशूलिन्वरदायक गरडातिगराळास्य गदान्मे नाशयाखिलम्। स्वरभानो सर्पवदन सुधाकर विमर्दन सुरासुरवरस्तुत्य सर्वदा त्वं प्रसीद मे। इति सम्प्रार्थितो राहुः दुष्टस्थानगतोऽपि वा सुप्रीतो जायते तस्य सर्वान् रोगान् विनाशयत्। विषान् जायते भीति महारोगस्य का कथा सर्वान् कामान् वाप्नोति नष्टं राज्यमवाप्नुयात्। एवं पठेदनुदिनं स्तवराजमेतं मर्त्यः प्रसन्नहृदयो विजितेन्द्रियो यः आरोग्यमायुरतुलं लभते सुपुत्रान् सर्वे ग्रहा विषमगाः सुरति प्रसन्नाः। इति राहुस्तोत्रम् सम्पूर्णम्। राहुस्तोत्रम् अथ राहुस्तोत्रप्रारम्भः।
वामदेव ऋषिः अनुष्टुप् छन्दः राहुर्देवता राहुप्रसाद सिद्ध्यर्थे जपे विनियोगः काश्यप उवाच शृण्वन्तु मुनयः सर्वे राहुप्रीतिकरं स्तवम् सर्वरोगप्रशमनं विषभीतिहरं परम् सर्वसम्पत्करं चैव गुह्यमेतदनुत्तमम् आदरेण प्रवक्ष्यामि श्रूयतामवधानतः राहुः सूर्यरिपुश्चैव विषज्वालिभयानन्ः सुधांशुवैरिष्यमात्मा विष्णु चक्रहितो बली भुजगेशस्तीक्ष्णदंष्ट्रक्रूरकर्माग्रहाधिपः द्वादशैतानि नामानि नित्यं यो नियत पठे जप्त्वा तु प्रतिमारम्यांसि सजामाशसु स्थिताम् नीलैर्गन्धाक्षतैः पुष्पैः भक्त्या सम्पूजयत्नतः विधिना वह्निमादाय दूर्वान्नाजाहुतिक्रमात् तन्मन्त्रेणैव जुहुयाद्यवदष्टोत्तरं शतम् हुत्वैवं भक्तिमान् राहुं प्रार्थयेत् ग्रहनायकम् सर्वापद्विनिवृत्त्यर्थं प्राञ्जलिः प्रणतो नरः राहुकराळवदन रविचन्द्रभयङ्कर तमोरूप नमस्तुभ्यं प्रसादं कुरु सर्वदा सिंहिकासुत सूर्यारे सिद्धगन्धर्वपूजित सिंहवाहनमस्तुभ्यं सर्वान् रोगान् निवारय कृपाणफलकाहस्तत्रिशूलिन्वरदायक गरळातिगराळास्य गदान्मे नाशयाखिलम् स्वरभानो सर्पवदन सुधाकर विमर्दन सुरासुरवरस्तुत्य सर्वदा त्वं प्रसीद मे इति सम्प्रार्थितो राहुः दुष्टस्थानगतोऽपि वा सुप्रीतो जायते तस्य सर्वान् रोगान् विनाशयत् विषान् जायते भीति महारोगस्य का कथा सर्वान् कामान् वाप्नोति नष्टं राज्यमवाप्नुयात् एवं पठेदनुदिनं स्तवराजमेतं मर्त्यर् प्रसन्नहृदयो विजितेन्द्रियो यः आरोग्यमायुरतुलं लभते सुपुत्रान् सर्वे ग्रहा विषमगाः सुरति प्रसन्नाः इति राहुस्तोत्रम् सम्पूर्णम् राहुस्तोत्रम् अथ राहुस्तोत्रप्रारम्भः ओमस्य श्रीराहुस्तोत्रमहामन्त्रस्य वामदेव ऋषिः अनुष्टुप् छन्दः राहुर्देवता
राहुप्रसादसिद्ध्यर्थे जपे विनियोगः काश्यप उवाच शृण्वन्तु मुनयः सर्वे राहुप्रीतिकरं स्तवम् सर्वरोगप्रशमनं विषभीतिहरं परम् सर्वसम्पत्करं चैव गुह्यमेतदनुत्तमम् आदरेण प्रवक्ष्यामि श्रूयतामवधानतः राहुः सूर्यरिपुश्चैव विषज्वालिभयानन्ः सुधांशु वैरिष्यमात्मा विष्णु चक्रहितो बली भुजगेशस्तीक्ष्णदंष्ट्रक्रूरकर्माग्रहाधिपः द्वादशैतानि नामानि नित्यं यो नियत पठे जप्त्वा तु प्रतिमारम्यां सजामाशसुस्थितां नीलैर्गन्धाक्षतैः पुष्पैः भक्त्या सम्पूजयत्नतः विधिना वह्निमादाय दूर्वान्नाजाहुतिक्रमात् तन्मन्त्रेणैव जुहुयाद्यवदष्टोत्तरं शतम् हुत्वैवं भक्तिमान् राहुं प्रार्थयेत् ग्रहनायकम् सर्वापद्विनिवृत्त्यर्थं प्राञ्जलिः प्रणतो नरः राहुकराळवदन रविचन्द्रभयङ्कर तमोरूप नमस्तुभ्यं प्रसादं कुरु सर्वदा सिंहिकासुत सूर्यारे सिद्धगन्धर्वपूजित सिंहवाहनमस्तुभ्यं सर्वान् रोगान् निवारय कृपाणफलकाहस्तत्रिशूलिन्वरदायक गरळातिगराळास्य गदान्मे नाशयाखिलम् स्वरभानो सर्पवदन सुधाकर विमर्दन सुरासुरवरस्तुत्य सर्वदा त्वं प्रसीद मे इति सम्प्रार्थितो राहुः दुष्टस्थानगतोऽपि वा सुप्रीतो जायते तस्य सर्वान् रोगान् विनाशयत् विषान जायते भीति महारोगस्य का कथा सर्वान् कामान् वाप्नोति नष्टं राज्यमवाप्नुयात् एवं पठेदनुदिनं स्तवराजमेतं मर्त्यर् प्रसन्नहृदयो विजितेन्द्रियो यः आरोग्यमायुरतुल लभते सुपुत्रान् सर्वे ग्रहा विषमगाः सुरति प्रसन्नाः इति राहुस्तोत्रम् सम्पूर्णम् राहुस्तोत्रम् अथ राहुस्तोत्रप्रारम्भः ॐ श्रीराहुस्तोत्रमहामन्त्रस्य वामदेव ऋषिः अनुष्टुप् छन्दः राहुर्देवता राहुप्रसादसिद्ध्यर्थे जपे विनियोगः काश्यप उवाच
शृण्वन्तु मुनयः सर्वे राहुप्रीतिकरं स्तवम् सर्वरोगप्रशमनं विषभीतिहरं परम् सर्वसम्पत्करं चैव गुह्यमेतदनुत्तमम् आदरेण प्रवक्ष्यामि श्रूयतामवधानतः राहुः सूर्यरिपुश्चैव विषज्वालिभयानन्ः सुधांशुवैरिष्यमात्मा विष्णु चक्रहितो बली भुजगेशस्तीक्ष्णदंष्ट्रक्रूरकर्माग्रहाधिपः द्वादशैतानि नामानि नित्यं यो नियत पठे जप्त्वा तु प्रतिमानं यांसि सजामाशसु स्थिताम् नीलैर्गन्धाक्षतैः पुष्पैः भक्त्या सम्पूजयत्नतः विधिना वह्निमादाय दूर्वान्नाजाहुतिक्रमात् तन्मन्त्रेणैव जुहुयाद्यवदष्टोत्तरं शतम् हुत्वैवं भक्तिमान् राहुं प्रार्थयेत् ग्रहनायकम् सर्वापद्विनिवृत्त्यर्थं प्राञ्जलिः प्रणतो नरः राहुकराळवदन रविचन्द्रभयङ्कर तमोरूप नमस्तुभ्यं प्रसादं कुरु सर्वदा सिंहिकासुत सूर्यारे सिद्धगन्धर्वपूजित सिंहवाहनमस्तुभ्यं सर्वान् रोगान् निवारय कृपाणफलकाहस्तत्रिशूलिन्वरदायक गरडातिगराळास्य गदान्मे नाशयाखिलम् स्वरभानो सर्पवदन सुधाकर विमर्दन सुरासुरवरस्तुत्य सर्वदा त्वं प्रसीद मे इति सम्प्रार्थितो राहुः दुष्टस्थानगतोऽपि वा सुप्रीतो जायते तस्य सर्वान् रोगान् विनाशयत् विषान् जायते भीति महारोगस्य का कथा सर्वान् कामान् वाप्नोति नष्टं राज्यमवाप्नुयात् एवं पठेदनुदिनं स्तवराजमेतं मर्त्यर् प्रसन्नहृदयो विजितेन्द्रियो यः आरोग्यमायुरतुल लभते सुपुत्रान् सर्वे ग्रहा विषमगाः सुरति प्रसन्नाः इति राहुस्तोत्रम् सम्पूर्णम् राहुस्तोत्रम् अथ राहुस्तोत्रप्रारम्भः ॐ श्रीराहुस्तोत्रमहामन्त्रस्य वामदेव ऋषिः अनुष्टुप् छन्दः राहुर्देवता राहुप्रसादसिद्ध्यर्थे जपे विनियोगः काश्यप उवाच शृण्वन्तु मुनयः सर्वे राहुप्रीतिकरं स्तवम् सर्वरोग
विषभीतिहरं परम् सर्वसम्पत्करं चैव गुह्यमेतदनुत्तमम् आदरेण प्रवक्ष्यामि श्रूयतामवधानतः राहुः सूर्यरिपुश्चैव विषज्वालिभयानन्ः सुधांशुवैरिष्यमात्मा विष्णु चक्राहितो बली भुजगेशस्तीक्ष्णदंष्ट्रक्रूरकर्माग्रहाधिपः द्वादशैतानि नामानि नित्यं यो नियत पठे जप्त्वा तु प्रतिमारम्यांसि सजामाशसु स्थिताम् नीलैर्गन्धाक्षतैः पुष्पैः भक्त्या सम्पूजयत्नतः विधिना वह्निमादाय दूर्वान्नाजाहुतिक्रमात् तन्मन्त्रेणैव जुहुयाद्यवदष्टोत्तरं शतम् हुत्वैवं भक्तिमान् राहुं प्रार्थयेत् ग्रहनायकम् सर्वापद्विनिवृत्त्यर्थं प्राञ्जलिः प्रणतो नरः राहुकराळवदन रविचन्द्रभयङ्कर तमोरूप नमस्तुभ्यं प्रसादं कुरु सर्वदा सिंहिकासुत सूर्यारे सिद्धगन्धर्वपूजित सिंहवाहनमस्तुभ्यं सर्वान् रोगान् निवारय कृपाणफलकाहस्तत्रिशूलिन्वरदायक गरळातिगराळास्य गदान् मे नाशयाखिलम् स्वरभानो सर्पवदन सुधाकर विमर्दन सुरासुरवरस्तुत्य सर्वदा त्वं प्रसीद मे इति सम्प्रार्थितो राहुः दुष्टस्थानगतोऽपि वा सुप्रीतो जायते तस्य सर्वान् रोगान् विनाशयत् विषान् जायते भीति महारोगस्य का कथा सर्वान् कामान् वाप्नोति नष्टं राज्यमवाप्नुयात् एवं पठेदनुदिनं स्तवराजमेतं मर्त्यर् प्रसन्नहृदयो विजितेन्द्रियो यः आरोग्यमायुरतुलं लभते सुपुत्रान् सर्वे ग्रहा विषमगाः सुरति प्रसन्नाः इति राहुः